येन त्वं सर्वयोगज्ञो ब्रह्मभूतो भविष्यसि। चित्तं पञ्चविधं प्रोक्तं क्षिप्तं मूढं महामते। विक्षिप्तं च तथैकाग्रं निरोधं भूमसंज्ञकम्। तत्र प्रकाशकर्तासौ चिन्तामणिहृदि स्थितः। साक्षाद्योगेशयोगज्ञैर्लभ्यते भूमिनाशनात्। चित्तरूपा स्वयं बुद्धिश्चित्तभ्रान्तिकरी मता। सिद्धिर्माया गणेशस्य मायाखेलक उच्यते। अतो गणेशमन्त्रेण गणेशं भज पुत्रक। तेन त्वं ब्रह्मभूतस्तं शान्तियोगमवाप्स्यसि। इत्युक्त्वा गणराजस्य ददौ मन्त्रं तथारुणिः। एकाक्षरं।